Namo Namaha. I am very happy to present a small Sanskrit conversation with my student, Srimati Priyadarshini. She completed the Prarambha course. So we did a small podcast and I have given the subtitles. So those who do not understand Sanskritam fully can make use of the subtitles. So by listening to Sanskritam, your learning will improve. There will be small mistakes in what she speaks because even she is a learner. So I request you to excuse her mistakes and give her some encouragement in the comments and also through your likes. Also, I am starting the next batch of Prarambha course from 19th March and a weekend batch starts on March 22nd. So if you are interested, please find the link in the description and also in the pinned comments. There you will find all the details about the course and you will also be able to enroll using that link. नमः सर्वेभ्यः. अद्य मया सह प्रियदर्शिनी महोदया अस्ति. सा मम प्रारम्भकक्षां समापितवती. इदानीं सा संस्कृतेन वक्तुं शक्नोति. बहु फ्लुयेण्ट् इति नास्ति चेदपि सा संस्कृतेन वाक्यानि रचयितुं शक्नोति, वार्तालापमपि कर्तुं शक्नोति. इदानीं तया सह संस्कृतेन वदामि. प्रियदर्शिनी महोदया, भवत्याः परिचयं करोतु. स्वपरिचयं. नमस्ते शुभा महोदये. मम नाम प्रियदर्शिनी. अहं नेदर्लाण्ड्स् देशे वसामि. अहं गृहिणी अस्मि. एतत् पूर्वम् अहं तन्त्रज्ञकार्यम् अकुर्वम्. अत्युत्तमम्. कथं भवती संस्कृतभाषायाम् आसक्तिः आगता? संस्कृतभाषा परिचयं श्लोकं वेदपारायणं श्रुत्वा मह्यं लभ्य. बहवः मूलेभ्यः भाषायाः विशेषणम् अहं ज्ञातवती. कथम् एकैक अक्षरस्य उच्चारः अस्ति, अस्माकं मुखस्य किं भागात् किं शब्दम् उद्गाहति, ह्रस्व दीर्घ प्लुत स्वराणि, उदात्तः अनुदात्तः स्वरित, एताः कथं मुख्यम् इति जानामि. अस्माकं महत्वपूर्ण गणितज्ञा अपि गणितज्ञसमीकरणानि अपि काव्यरूपेण अरचयन् इति संस्कृतभाषायाम् आसक्तिः आगता. अत्युत्तमम्. किमर्थं संस्कृतं शिक्षणीयम् इति भवती निश्चितवती? मम पुत्रः अर्जुनः भवत्याः संस्कृत कक्षाम् अपठत् 2020 वर्षे. तत् समये अहमपि मम पुत्रेण सह कक्षायाम् आसम्. तदनन्तरं भवत्याः यूट्यूब् वीडियोस् अपि अहं दृष्टवती. तद् बहु उपयुक्त अस्ति. परन्तु एतद् वयसे संस्कृत भाषा शिक्षणं कर्तुं शक्नोमि वा इति सन्देहम् आसीत्. परन्तु भवती पठनं करणाय वयस्सीमा नास्ति इति भवत्याः वीडियोस् मध्ये कक्षायां मध्ये अपि वदति. संस्कृतभाषा कठिनं वा इति सन्देहः अपि अस्ति. परन्तु अस्माकं इतिहासं, पुराणानि, साहित्यानि मध्ये मह्यं अभिरुचि अस्ति. एताः कारणेभ्यः अहं संस्कृतभाषा शिक्षणीया इति निश्चितवती. अत्युत्तमम्. बहु विषयान् उक्तवती. अस्माकं संस्कृते किं किं बहु विषयाः सन्ति. इदानीं भवती प्रारम्भकक्षां समापितवती.
संस्कृतं किञ्चित् शिक्षितवती अस्ति। तेन किमपि प्रयोजनम् अभवत् वा भवत्यै? निश्चयं प्रयोजनम् अभवत्। अहम् अपि आधारभूतः व्याकरणानि जानामि। अहं लिङ्गं वचनं भिन्न विभक्ति लोट्लकारः लट्लकारः लङ्लकारः प्रत्यय सर्वनाम इत्यादि जानामि। तत् इदानीं यतः भवती एतत् सर्वं जानाति, किमपि श्लोकं किमपि पठति चेत् किञ्चित् अवगन्तुं शक्नोति वा अर्थम्? आम्, किञ्चित् अवगन्तुं शक्नोमि। सरलश्लोकाः चेत् अवगन्तुं शक्यते इति अहं चिन्तयामि। किञ्चित् कठिनश्लोकाः किञ्चित् किञ्चित् एव अवगन्तुं शक्यते। आम् आम् विभक्ति अवगन्तुं शक्नोमि। इदानीं किमपि भवती प्रतिदिनं किमपि श्लोकं तथा वदति वा? किमपि किं स्तोत्रं वा श्लोकं वा वदति प्रतिदिनं? तत् महालक्ष्मी अष्टकं महालक्ष्मी अष्टकं। तस्य अर्थं भवती ज्ञातुं शक्नोति वा? किञ्चित् ज्ञातुं शक्नोमि। उत्तमम्। अनन्तरम् अर्थं ज्ञात्वा वदति चेत् विना अर्थं ज्ञात्वा वचनेन अथवा अर्थं ज्ञात्वा वचने एतयोः भेदः ज्ञायते वा? अस्ति, अस्तु, भेदः अस्ति। भक्तिपूर्वं वदामि शक्नोमि सत्यं। मम कक्षायाः विषये कथं ज्ञातवती भवती? भवत्याः कक्षायां विषये फेस्बुक् तः। तदा भवत्याः पुत्रः अर्जुनः तत्समये। प्रारम्भकक्षायाः अनुभवः कथम् आसीत्? बहु उत्तमम् आसीत्। प्रारम्भकक्षायाः पाठः विस्तारः आसीत्। सर्वे पाठः भवती बहु श्रद्धां करोति। लैव् रेकार्डिङ्ग्स् लैव् क्लासेस् सर्वे पाठ रेकार्डिङ्ग्स् लैफ् टैम् एक्सेस् अस्ति। लैव् क्लासेस् मध्ये भवती एकैक छात्रस्य वाक्यानि श्रुत्वा प्रतिक्रिया दत्तवती। एकैक छात्रस्य सन्देहाः अपि स्पष्टीकृतवती। सहपाठिया सह संवादं कर्तुम् अवकाशं प्राप्तः। तत् युष्माकं गणे तु बहु अधिकम् इंटराक्शन् बहु आसीत्। सम्यक् आसीत्, बहु सम्यक् आसीत्। धन्यवादः। कक्षां समाप्य इदानीं भवत्याः संस्कृतभाषायाः कौशलं कथम् अस्ति? कस्मिन् स्तरे अस्ति? अहं लघु मध्यम च वाक्यानि रचयितुं शक्नोमि। श्लोकाम् अर्थं अपि अवगन्तुं शक्नोमि। अनन्तरम् इदानीं श्लोकपठने, इदानीं किमपि श्लोकं स्वीकरोति चेत् श्लोकस्य पठने उच्चारणे किमपि भवती तस्मिन् अभिवृद्धिं दृष्टवती वा? किमपि आम् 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 पूर्वम् इदानीं कथम् अस्ति इति? आम्, उच्चारणम् उत्तमम् अभवत्। यतः बहु संस्कृतस्य उपयोगं करोति खलु कक्षायां पठनसमये, अतः स्वाभाविकतया नेचुरलि तत् सम्यक् भवत्येव। प्राण महाप्राण तद्विषये
ज्ञातुं शक्नोमि। आम्। बहवः संस्कृतं शिक्षितुम् इच्छन्ति, केचन आरम्भमेव न कुर्वन्ति, केचन आरम्भं कुर्वन्ति परन्तु मध्ये स्थगयन्ति। बहु कारणानि भवन्ति, अहम् अवगच्छामि। परन्तु भवती समापितवती अस्ति प्रारम्भकक्षां सम्पूर्णतया, अतः भवत्याः अनुभवात् किमपि अन्येभ्यः उपायं सूचयितुम् इच्छति चेत् वदतु। भवत्यै अपि किमपि मध्ये विघ्नाः आगताः स्युः तथापि भवती समापितवती, अतः किमपि अन्येभ्यः उपायं सूचयितुम् इच्छति चेत् कृपया वदतु। अस्माकं जीवने बहु कार्याणां मध्ये वयं व्यस्तस्तः, परन्तु संस्कृतं केवलं भाषा अपि नास्ति। संस्कृतभाषायाः विद्याप्राप्तं सुलभं नास्ति। एतद् महत्वपूर्ण अवकाशस्य उपयोगं वयं करिष्यामः। शिक्षणं न कदापि समापयति इति अहं स्वस्यै वदामि, सर्वेभ्यः अपि वदामि। अनन्तरं प्रतिदिनम् अभ्यासः अपि बहु मुख्यम्। भवती प्रतिदिनम् अभ्यासं करोति स्म वा? प्रतिदिनं यदा शक्नोमि तदा अहं करोमि। तद् अस्तु, परन्तु मनसि भवती प्रतिदिनं मया अभ्यासः करणीयः, उत्तमम्। कियत् कालं करोति स्म अभ्यासं प्रतिदिनम्? अर्धघण्टा वा 15 निमेषाः वा तथा? 1 घण्टा करोमि। ओ अस्तु, उत्तमम्। अभ्यासः इत्युक्ते भवती किं कृतवती? वीडियो पाठं दृष्टवती? आम् आम्, कक्षा वीडियो पाठं दृष्टवती। विभक्तिः दृष्टवती। अत्रं तत्र वर्क्शीट्स् दत्तवती, तदपि भवती कृतवती वा? किञ्चित् कृतवती, करोमि। उत्तमम्। तत् सम्पूर्णं कर्तुं न शक्य, बहु अस्ति कर्तुं न शक्यते चेदपि किञ्चित् किञ्चित् अभ्यासार्थं कर्तुं शक्यते, उत्तमम् एव। अनन्तरं रामशब्दं सर्वं भवती कण्ठस्थीकृतवती वा? रामशब्दं मेमरैस् करोमि। अस्तु। रमाशब्दं तत् शब्दं यत् शब्दे पूर्णं मेमरैस् न करोमि। चिन्ता नास्ति, मेमरैस् करणीयमेव इति नास्ति, बहु वाक्यानि रचयामः चेदपि उपयोगाय भवति, परन्तु कण्ठस्थीकरणं क्रियते चेदपि उत्तममेव। बालाः बहु सम्यक् कर्तुं शक्नुवन्ति। इति कारणात् अहं प्रतिदिनं रामशब्द रमाशब्द मेमरैस् श्रुत्वा, भवत्याः रेकार्डिङ्ग्स् श्रुत्वा अहं मेमरैस् करोमि। सः एव उपायः, ज्येष्ठाः अपि मेमरैस् कर्तुं शक्नुवन्ति। प्रतिदिनं शृणुमः चेत् आगच्छति, स्वयम् आगच्छति। अन्ते भवती अन्यत् किमपि वक्तुम् इच्छति वा? भवत्याः पाड्कास्ट् मध्ये आवां सम्भाषणम् अकुर्व, एतत् अवकाशस्य बहु धन्यवादाः। अहं संस्कृतभाषा शिक्षणं न स्थगयामि। अहं भवत्याः बहु कृतज्ञा अस्मि। धन्यवादः। ममापि अहोभाग्यं, भवती बहु सम्यक् कक्षायामपि बहु सम्यक् वाक्यानि रचयति स्म। इदानीमपि एतस्मिन् पाड्कास्ट् मध्ये बहु सम्यक् संस्कृतेन उक्तवती, मम बहु सन्तोषः अस्ति। अर्जुनः अपि बहु उत्तमः छात्रः आसीत्, भवत्याः पुत्रः
सः बहु सम्यक् वाक्यानि रचयति स्म, सम्यक् वक्तुमपि शिक्षितवान्. इदानीं स्मरति वा संस्कृतं? बहु वर्षाणि अभवन्. अहं प्राक्टिस् कर्तुं समये सा अपि किञ्चित् श्रुत्वा वदति. उत्तमम्. तर्हि अत्र वयम् एतत् पाड्कास्ट् समापयामः. बहु धन्यवादः प्रियदर्शिनी महोदय. अनन्तरं ये एतत् पाड्कास्ट् पश्यन्ति कृपया प्रोत्साहं यच्छन्तु. कमेण्ट्स्, लैक्स् द्वारा प्रोत्साहं यच्छन्तु. अस्तु, अग्रिमे चित्रे मेलितास्मि. नमो वा. धन्यवादः शुभा महोदय.